ओम श्री गुरुभ्यो नमः। हरि ओम श्री गणेशाय नमः। श्री मात्रे नमः। ओम श्री सदाशिवकुटुम्बिन्यै नमः। श्रीमद्देवी भागवत महापुराणம் ஸ்கந்தம் 1 அத்தியாயம் 1. சூத முனிவரிடம் சௌனகாதியர்கள் சந்தேகங்கள் கேட்பது. ओम नमश्चंडिकायै। ओम सर्वचैतन्यरूपां ताम् आद्यां विद्यां च धीमहि बुद्धिं यान प्रचोदयात्। सौनकोवाच सूत महाभागधन्योऽसि पुरुषर्षभ यदतीतास्त्वया सम्यक् पुराणसंहिता शुभाः। 18 पुराणानि कृष्णेन मुनिना नग कथितानि सुदिव्यानि पठितानि त्वया नग। पंचलक्षणयुक्तानि सरहस्यानि मानद त्वया ज्ञातानि सर्वाणि व्यासात् सत्यवती सुतात्। अस्माकं पुण्ययोगेन प्राप्तस्त्वं क्षेत्रमुत्तमं दिव्यं विश्वसनं पुण्यं कलिदोषविवर्जितं समाजोऽयं मुनीनां हि श्रोतुकामोऽस्ति पुण्यदां पुराणसंहितां सूत ब्रूहि त्वं न समाहितः दीर्घायुर्भव सर्वज्ञ तापत्रयविवर्जितः कथयात्ममहाभाग पुराणं ब्रह्मसंहितं श्रोत्रेन्द्रिययुतासूत नरास्वाद विचक्षणाः न शृण्वन्ति पुराणानि वञ्चिता विधिना हि ते यथा जिह्वेन्द्रियाह्लादः षड्रसैः प्रतिपद्यते तथा श्रोत्रेन्द्रियाह्लादो वचोभिः सुधियां स्मृतः। अतः सर्वे द्विजा सौम्य श्रोतुकामा समाहिताः वर्धन्ते नैमिषारण्ये क्षेत्रे कलिभयार्दिताः। येन केनापि उपायेन कालातिवाहनं स्मृतं व्यसनैरिह मूर्खाणां बुधानां शास्त्रचिन्तनैः। शास्त्राण्यपि विचित्राणि जल्पवादयुधानि च नानार्थवादयुक्तानि हेतुमन्ति बृहन्ति च। सात्विकं तत्र वेदान्तं मीमांसा राजसम्मतं तामसं न्यायशास्त्रं च हेतुवादापि यन्त्रितं। तथैव च पुराणानि त्रिगुणानि कथानगैः कथितानि त्वया तत्र भागवतं पुण्यं पंचमं वेदसंहितं कथितं स त्वया पूर्वं सर्वलक्षणसंयुतम् उद्देशमात्रेण तदा कीर्तितं परमाद्भुतं मुक्तिप्रदं मुमुक्षूणां कामदं धर्मदं तथा विस्तरेण तदाख्याहि पुराणोत्तममादरात्। श्रोतुकामा द्विजा सर्वे दिव्यं भागवतं शुभं त्वं तु जानासि धर्मज्ञ पौराणीं संहितां किल कृष्णोक्तां गुरुभक्तत्वात् सम्यक् सत्त्वगुणाश्रयः श्रुतान्यन्यानि सर्वज्ञ त्वन्मुखानि श्रुतानि च नैव तृप्तिं व्रजामोऽद्य सुधापान्। सुधापाननिमित्तं यत् कृता यज्ञा सहस्रशः न शान्तिमधिगच्छामः सूतः सर्वात्मना वयं मखानां हि बलं स्वर्गः स्वर्गात् प्रश्यवनं पुनः। एवं संसारचक्रेऽस्मिन् भ्रमणं च निरन्तरं विना ज्ञानेन सर्वज्ञ नैव मुक्तिः कदाचन। प्रमतां कालचक्रेऽत्र नराणां त्रिगुणात्मके अतः सर्वरसोपेदं पुण्यं भागवतं वत पावनं मुक्तिदं गुह्यं मुमुक्षूणां सदा प्रियम्। इति श्रीमद्देवी भागवत महापुराणे 18सहस्रयां संहितायां प्रथमस्कन्धे शौनकप्रश्नो नाम प्रथमोऽध्यायः। ओम श्री जगदम्बार्पणमस्तु।